बालसूर्यप्रतीकाशां बन्धूकप्रसवारुणां विधिविष्णुशिवस्तुत्यां देवगन्धर्वसेवितां रक्तारविन्दसङ्काशां सर्वाभरणभूषितां शिवदूतीं नमस्यामि रत्नसिंहासनस्थिताम्। बालसूर्यप्रतीकाशां बन्धूकप्रसवारुणां विधिविष्णुशिवस्तुत्यां देवगन्धर्वसेवितां रक्तारविन्दसङ्काशां सर्वाभरणभूषितां शिवदूतीं नमस्यामि रत्नसिंहासनस्थिताम्। बालसूर्यप्रतीकाशां बन्धूकप्रसवारुणां विधिविष्णुशिवस्तुत्यां देवगन्धर्वसेवितां रक्तारविन्दसङ्काशां सर्वाभरणभूषितां शिवदूतीं नमस्यामि रत्नसिंहासनस्थिताम्। बालसूर्यप्रतीकाशां बन्धूकप्रसवारुणां विधिविष्णुशिवस्तुत्यां देवगन्धर्वसेवितां रक्तारविन्दसङ्काशां सर्वाभरणभूषितां शिवदूतीं नमस्यामि रत्नसिंहासनस्थिताम्। बालसूर्यप्रतीकाशां बन्धूकप्रसवारुणां विधिविष्णुशिवस्तुत्यां देवगन्धर्वसेवितां रक्तारविन्दसङ्काशां सर्वाभरणभूषितां शिवदूतीं नमस्यामि रत्नसिंहासनस्थिताम्। बालसूर्यप्रतीकाशां बन्धूकप्रसवारुणां विधिविष्णुशिवस्तुत्यां देवगन्धर्वसेवितां रक्तारविन्दसङ्काशां सर्वाभरणभूषितां शिवदूतीं नमस्यामि रत्नसिंहासनस्थिताम्। बालसूर्यप्रतीकाशां बन्धूकप्रसवारुणां विधिविष्णुशिवस्तुत्यां देवगन्धर्वसेवितां रक्तारविन्दसङ्काशां सर्वाभरणभूषितां शिवदूतीं नमस्यामि रत्नसिंहासनस्थिताम्। बालसूर्यप्रतीकाशां बन्धूकप्रसवारुणां विधिविष्णुशिवस्तुत्यां देवगन्धर्वसेवितां रक्तारविन्दसङ्काशां सर्वाभरणभूषितां शिवदूतीं नमस्यामि रत्नसिंहासनस्थिताम्। बालसूर्यप्रतीकाशां बन्धूकप्रसवारुणां विधिविष्णुशिवस्तुत्यां देवगन्धर्वसेवितां रक्तारविन्दसङ्काशां सर्वाभरणभूषितां शिवदूतीं नमस्यामि रत्नसिंहासनस्थिताम्। बालसूर्यप्रतीकाशां बन्धूकप्रसवारुणां विधिविष्णुशिवस्तुत्यां देवगन्धर्वसेवितां रक्तारविन्दसङ्काशां सर्वाभरणभूषितां शिवदूतीं नमस्यामि रत्नसिंहासनस्थिताम्। बालसूर्यप्रतीकाशां बन्धूकप्रसवारुणां विधिविष्णुशिवस्तुत्यां देवगन्धर्वसेवितां रक्तारविन्दसङ्काशां सर्वाभरणभूषितां शिवदूतीं नमस्यामि रत्नसिंहासनस्थिताम्। बालसूर्यप्रतीकाशां बन्धूकप्रसवारुणां विधिविष्णुशिवस्तुत्यां देवगन्धर्वसेवितां रक्तारविन्दसङ्काशां सर्वाभरणभूषितां शिवदूतीं नमस्यामि रत्नसिंहासनस्थिताम्। बालसूर्यप्रतीकाशां बन्धूकप्रसवारुणां विधिविष्णुशिवस्तुत्यां देवगन्धर्वसेवितां रक्तारविन्दसङ्काशां सर्वाभरणभूषितां शिवदूतीं नमस्यामि रत्नसिंहासनस्थिताम्। बालसूर्यप्रतीकाशां बन्धूकप्रसवारुणां विधिविष्णुशिवस्तुत्यां देवगन्धर्वसेवितां रक्तारविन्दसङ्काशां सर्वाभरणभूषितां
शिवदूतीं नमस्यामि रत्नसिंहासनस्थिताम् बालसूर्यप्रतीकाशां बन्धूकप्रसवारुणां विधिविष्णुशिवस्तुत्यां देवगन्धर्वसेवितां रक्तारविन्दसङ्काशां सर्वाभरणभूषितां शिवदूतीं नमस्यामि रत्नसिंहासनस्थिताम् बालसूर्यप्रतीकाशां बन्धूकप्रसवारुणां विधिविष्णुशिवस्तुत्यां देवगन्धर्वसेवितां रक्तारविन्दसङ्काशां सर्वाभरणभूषितां शिवदूतीं नमस्यामि रत्नसिंहासनस्थिताम् बालसूर्यप्रतीकाशां बन्धूकप्रसवारुणां विधिविष्णुशिवस्तुत्यां देवगन्धर्वसेवितां रक्तारविन्दसङ्काशां सर्वाभरणभूषितां शिवदूतीं नमस्यामि रत्नसिंहासनस्थिताम् बालसूर्यप्रतीकाशां बन्धूकप्रसवारुणां विधिविष्णुशिवस्तुत्यां देवगन्धर्वसेवितां रक्तारविन्दसङ्काशां सर्वाभरणभूषितां शिवदूतीं नमस्यामि रत्नसिंहासनस्थिताम् बालसूर्यप्रतीकाशां बन्धूकप्रसवारुणां विधिविष्णुशिवस्तुत्यां देवगन्धर्वसेवितां रक्तारविन्दसङ्काशां सर्वाभरणभूषितां शिवदूतीं नमस्यामि रत्नसिंहासनस्थिताम् बालसूर्यप्रतीकाशां बन्धूकप्रसवारुणां विधिविष्णुशिवस्तुत्यां देवगन्धर्वसेवितां रक्तारविन्दसङ्काशां सर्वाभरणभूषितां शिवदूतीं नमस्यामि रत्नसिंहासनस्थिताम् बालसूर्यप्रतीकाशां बन्धूकप्रसवारुणां विधिविष्णुशिवस्तुत्यां देवगन्धर्वसेवितां रक्तारविन्दसङ्काशां सर्वाभरणभूषितां शिवदूतीं नमस्यामि रत्नसिंहासनस्थिताम् बालसूर्यप्रतीकाशां बन्धूकप्रसवारुणां विधिविष्णुशिवस्तुत्यां देवगन्धर्वसेवितां रक्तारविन्दसङ्काशां सर्वाभरणभूषितां शिवदूतीं नमस्यामि रत्नसिंहासनस्थिताम् बालसूर्यप्रतीकाशां बन्धूकप्रसवारुणां विधिविष्णुशिवस्तुत्यां देवगन्धर्वसेवितां रक्तारविन्दसङ्काशां सर्वाभरणभूषितां शिवदूतीं नमस्यामि रत्नसिंहासनस्थिताम् बालसूर्यप्रतीकाशां बन्धूकप्रसवारुणां विधिविष्णुशिवस्तुत्यां देवगन्धर्वसेवितां रक्तारविन्दसङ्काशां सर्वाभरणभूषितां शिवदूतीं नमस्यामि रत्नसिंहासनस्थिताम् बालसूर्यप्रतीकाशां बन्धूकप्रसवारुणां विधिविष्णुशिवस्तुत्यां देवगन्धर्वसेवितां रक्तारविन्दसङ्काशां सर्वाभरणभूषितां शिवदूतीं नमस्यामि रत्नसिंहासनस्थिताम् बालसूर्यप्रतीकाशां बन्धूकप्रसवारुणां विधिविष्णुशिवस्तुत्यां देवगन्धर्वसेवितां रक्तारविन्दसङ्काशां सर्वाभरणभूषितां शिवदूतीं नमस्यामि रत्नसिंहासनस्थिताम् बालसूर्यप्रतीकाशां बन्धूकप्रसवारुणां विधिविष्णुशिवस्तुत्यां देवगन्धर्वसेवितां रक्तारविन्दसङ्काशां सर्वाभरणभूषितां शिवदूतीं नमस्यामि रत्नसिंहासनस्थिताम्